श्री परमात्मने नमः। अथ सप्तमोऽध्यायः। श्री भगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः। यज् ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यति। मनुष्याणां सहस्रेषु कश्चिद्यत्यति सिद्धये यततामपि सिद्धानां कश्चिन्मामि वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु। पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतास्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितां। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहं तेषु मे मयि। त्रिभिर्गुणमयैर्भावैर्एभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा। मायया प्रहितज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवेति ज्ञानी त्वामेव मे मतम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतः ज्ञाना प्रपद्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विदधाम्यहम्। स्वतया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्येव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः। परं भावमजानन्तु मामव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य
योगमाया समावृतः मूढोऽयं नाभिजानाति लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्दगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्ण अध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। श्रीरुचिकृतं पितृस्तुतिः रुचिर्वाच नमस्तेऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतां देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे नमस्तेऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः नमस्तेऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै नमस्तेऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि तं मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं परां नमस्तेऽहं पितॄन् मर्त्यैरर्चयन्ति भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्तेऽहं पितॄन् विप्रैरर्चयन्ति भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्तेऽहं पितॄन्येवै तर्पयन्तिरण्यवासिभिः वह्नि श्राद्धैर्यताहारैस्तपोनिधूर्तकल्मषै नमस्तेऽहं पितृर्विप्रैर्नैष्टिकैर्धर्मचारिभिः यं संयात्मभिर्नित्यं सन्तर्पयन्ति समाधिभिः नमस्तेऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान् नमस्तेऽहं पितॄन् वैश्यैरर्चयन्ति भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्तेऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः नमस्तेऽहं पितॄन् श्राद्धे पाताले ये महासुरै सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा नमस्तेऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिषुभिः नमस्तेऽहं पितॄन् श्राद्धैर्सर्वे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते पितॄन्नमस्ते निवसन्ति साक्षाद्ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारपूजास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ते परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरात्मेष विमुक्तहेतून् पितॄन्नमस्ते दिवये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ति तेऽस्मिन् पितरः समस्ता
इच्छावतां ये प्रदिशन्ति कामान् सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्यैरश्मिसुरेर्कबिम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्नयतोर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खण्डमांसेन सुरेरभीष्टे कृष्णैतिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्नभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेऽभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशाम्ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा श्रीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराराममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतीचीनमाज्यपास्तद्व उदीचीमविसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्धः षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तेते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबल गणा पञ्च तथैवेते पितॄणां पापनाशन सुखदो धन्यदाश्चान्यो धर्मदोदन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो
दक्षमारीचयोस्तथा सप्तोर्षाणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणि योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद्विभातं क्वचिदतिरोहितम् अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद्गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमाययातानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय
नमोपवर्गाय परायणाय गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय नस्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन लयस्य विपल्लवस् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरु भगवन्नमस्ते तं वीक्ष्य पीडदमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् श्रीपितृगायत्री स्तोत्रम् ॐ पितृगणाय विद्महे जगद्धारिणे धीमहि तन्नो पितृप्रचोदयात् ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च
नमः स्वाहायै स्वधायै नित्यमेव नमो नमः। मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः। यज् ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यत्यति सिद्धये यततामपि सिद्धानां कश्चिन्मामि वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च। अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु। पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतास्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितां। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्तैवेति तन्विद्धि न त्वहं तेषु मे मयि। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत्। मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा। मायया प्रहितज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुन। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवेति ज्ञानी त्वामेव मे मताम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतः ज्ञाना प्रपद्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विदधाम्यहम्। स्वतया श्रद्धया युक्तस्तस्याराधनमीहते। लभते च ततः कामान् मय्येव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः। परं भावमजानन्तु मामव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः।
मूढोऽयं नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्दगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्ण अध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। श्रीरुचिकृतं पितृस्तुतिः। रुचिर्वाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे नमस्येऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै नमस्येऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि तं मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं परां नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः नमस्येऽहं पितॄन् विप्रैरर्चयन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः नमस्येऽहं पितॄन्येवै तर्पयन्तेरण्यवासिभिः वह्ने श्राद्धैर्यताहारैस्तपोनिधूर्तकल्मषै नमस्येऽहं पितृर्विप्रैर्नैष्टिकैर्धर्मचारिभिः यं संयात्मभिर्नित्यं सन्तर्पयन्ते समाधिभिः नमस्येऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान् नमस्येऽहं पितॄन् वैश्यैरर्चयन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरै सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा नमस्येऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिप्सुभिः नमस्येऽहं पितॄन् श्राद्धैर्सर्पे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोके महीतले वा तथान्तरिक्षे च सुरारपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम् पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरात्मैष विमुक्तहेतून् पितॄन्नमस्ये दिवये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्
सुरत्वमिन्द्रत्वमितोऽधिकं वा गजास्वरत्नानि महागृहाणि सोमस्यैरश्मिसुरेर्कविम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितरोन्न यतोर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितरोन्नतो ये खण्डमांसेन सुरेरभीष्टे कृष्णै तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्नभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेभ्युदये च पूज्या प्रयान्तु ते मे पितरोऽत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशाम्ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेऽस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा तीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराणामरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतेचीनमाज्यपास्तद्व उदीचीमभिसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तेते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबल गणा पञ्च तथैवेते पितॄणां पापनाशन सुखदो धन्यदाश्चान्यो धर्मदो धन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा
सप्तोर्षाणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणि योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु सदा भुजः। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यस्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितं अविद्धदृक्षाक्षुभयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमायया तानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिराम्बिदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे असताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय
गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय नष्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धम् वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्न तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्याचकलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस् तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहं श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतो वससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानस् चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिलगुरु भगवन्नमस्ते तं वीक्ष पीडतमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् श्रीपितृगायत्री स्तोत्रम् ॐ पितृगणाय विद्महे जगद्धारिणे धीमहि तन्नो पितृप्रचोदयात् ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वहायै स्वधायै
नित्यमेव नमो नमः। मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानमिदं वक्ष्यामि शेषतः। यज् ज्ञात्वा नेह भूयोऽन्यज् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कश्चिद्यत्यति सिद्धये यततामपि सिद्धानां कश्चिन्मामि वेत्ति तत्त्वतः। भूमिरापो नलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय। अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः खे पौरसं नृषु। पुण्यो गन्धः पृथिव्यां च तेजसश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतास्मि तेजस्तेजस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितां। धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्तैवेति तन्विद्धि न त्वहं तेषु मे मयि। त्रिभिर्गुणमयैर्भावैरेभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी हेषा गुणमयी मम माया दुरत्यया। मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृतनो मूढा प्रपद्यन्ते नराधमा। मायया प्रहितज्ञाना आसुरं भावमाश्रिता। चतुर्विधा भजन्ते मां जना सुकृतनोऽर्जुना। आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ। तेषां ज्ञानी नित्ययुक्ता एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवेति ज्ञानी त्वामेव मे मताम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिं। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेवः सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतः ज्ञाना प्रपद्यन्तेऽन्यदेवता। तं तं नियममास्थाय प्रकृत्या नियता स्वया। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्य चलां श्रद्धां तामेव विदधाम्यहम्। स्वतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान् मय्येव विहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसाम्। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते माम बुद्धयः। परं भावमजानन्तु मामव्ययमनुत्तमम्। नाहं प्रकाशः सर्वस्य योगमाया समावृतः। मूढोऽयं नाभिजानाति
लोको मामजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। येषां त्वन्दगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः। जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्ण अध्यात्मं कर्म चाखिलं। साधिभूताधिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। श्रीरुचिकृतं पितृस्तुतिः रुचिर्वाच नमस्येऽहं पितॄन् भक्त्या ये वसन्त्यधिदेवतं देवैरपि हि तर्प्यन्ते ये श्राद्धेषु सदुत्तरे। नमस्येऽहं पितॄन् स्वर्गे ये तर्पयन्ते महर्षिभिः श्राद्धैर्मनुमैर्भक्त्या भुक्तिमुक्तिमभुप्सुभिः। नमस्येऽहं पितॄन् स्वर्गे सिद्धा सन्तर्पयन्ति यान् श्राद्धेषु दिव्यैर्सकलैर्रूपहारैरनुत्तमै। नमस्येऽहं पितॄन् भक्त्या ये चर्यन्ते गुह्यकैर्दिवि तं मयत्वेन वाञ्छद्भिर्ऋद्धिमायन्त किं परां। नमस्येऽहं पितॄन् मर्त्यैरर्चयन्ते भुवि ये सदा श्राद्धेषु श्रद्धयाभीष्ट लोकपुष्टिप्रदायिनः। नमस्येऽहं पितॄन् विप्रैरर्चयन्ते भुवि ये सदा वाञ्छिताभीष्टलाभाय प्रजापत्यप्रदायिनः। नमस्येऽहं पितॄन्येवै तर्पयन्तेरण्यवासिभिः वह्नि श्राद्धैर्यताहारैस्तपोनिधूर्तकल्मषै। नमस्येऽहं पितृर्विप्रैर्नैष्टिकैर्धर्मचारिभिः यं संयात्मभिर्नित्यं सन्तर्पयन्ते समाधिभिः। नमस्येऽहं पितॄन् श्राद्धैर्राजन्यास्तर्पयन्ति यान् कव्यैरशेषैर्विधिर्वलोकद्वयफलप्रदान्। नमस्येऽहं पितॄन् वैश्यैरर्चयन्ते भुवि ये सदा स्वकर्माभिरतैर्नित्यं पुष्पधूपान्नवारिभिः। नमस्येऽहं पितॄन् श्राद्धे शूद्रैरपि च भक्तितः सन्तर्पयन्ते जगत्कृष्णं नाम्नाख्याताः सुकालिनः। नमस्येऽहं पितॄन् श्राद्धे पाताले ये महासुरै सन्तर्पयन्ते सुधाहारास्त्यक्तदम्भमदै सदा। नमस्येऽहं पितॄन् श्राद्धैरर्चयन्ते ये रसातले भोगैरशेषैर्विधिर्वन्न नागैर्कामानभिप्सुभिः। नमस्येऽहं पितॄन् श्राद्धैर्सर्वे सन्तर्पितान् सदा तत्रैर्विधिवन्मन्त्र भोगसम्पत्समन्विते। पितॄन्नमस्ये निवसन्ति साक्षाद्ये देवलोकेऽथ महीतले वा तथान्तरिक्षे च सुरारपूज्यास्ते वै प्रतीच्छन्तु मयोपनीतम्। पितॄन्नमस्ये परमार्थभूता ये वै विमाने निवसन्त्यमूर्ता यजन्ति यानस्तमलैर्मनोभिर्योगीश्वरात्मैष विमुक्तहेतून्। पितॄन्नमस्ये दिवये च मूर्ता स्वधा भुजः काम्यफलाभिसन्धौ प्रदानसक्ता सकलेप्सितानां विमुक्तिदायेन विसंहितेषु तृप्यन्ते तेऽस्मिन् पितरः समस्ता इच्छावतां ये प्रदिशन्ति कामान्। सुरत्वमिन्द्रत्वमितोऽधिकं वा
गजास्वरत्नानि महागृहाणि सोमस्यैरश्मिसुरैर्कविम्बे शुक्ले विमाने च सदा वसन्ति तृप्यन्तु तेऽस्मिन् पितॄन्न ऋतुर्गैर्गन्धादीना पुष्टिमितो व्रजन्तु येषां हुताग्नौ हविषा च तृप्तिर्ये भुजन्ति विप्रशरीरसंस्था ये पिण्डदानेन मुदं प्रयान्ति तृप्यन्तु तेऽस्मिन् पितॄन्नतो ये खण्डमांसेन सुरैरभीष्टै कृष्णै तिलैर्दिव्यमनोहरैश्च कालेन साकेन महर्षिवर्ये सम्प्रीणितास्ते मुदमत्र यान्तु कव्यान्नशेषाणि च यान्नभीष्टान्यतीव तेषां मम पूजितानां तेषां च सन्निध्यमिहास्तु पुष्प गन्धाम्बुभोज्येषु मया कृतेषु दिने दिने ये प्रतिगृह्णतीर्चां मासान्तपूज्या भुवयेष्टकासु ये वत्सरान्तेभ्युदये च पूज्या प्रयान्तु ते मे पितरुत्र तुष्टिं पूज्या द्विजानां कुमरेन्दुभासो ये क्षत्रियाणां ज्वलनार्कवर्णा तथा विशां ये कनकावदाता नीलिप्रभाशूद्रजनस्य ये च तेस्मिन् समस्ता मम पुष्पगन्ध धूपाम्बुभोज्यादिनिवेदनेन तथाग्निहोमेन च यान्ति तृप्तिं सदा पितृभ्यः प्रणतोऽस्मि तेभ्यः ये देव पूर्वाण्यवितृप्तहेतुर्स्रन्ति कव्यानि शुभाहृतानि तृप्तास ये भूतिसृजो भवन्ति तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः रक्षांसि भूतान्यसुरास्तथोग्रा तीर्णाशयन्तु त्वशिवं प्रजानाम् आद्यासुराराममरेश पूज्यास्तृप्यन्तु तेऽस्मिन् प्रणतोऽस्मि तेभ्यः अग्निख्वाता वर्हिखद आज्यपासोमपास्तथा व्रजन्तु तृप्तिं श्राद्धेऽस्मिन् पितरस्तर्पिता मया अग्निख्वाता पितृगणा प्राचीं रक्षन्तु मे दिशं तथा वर्हिखदा पान्तु यां यां मे पितरः सदा प्रतीचीनमाज्यपास्तद्व उदीचीमभिसूमपा रक्षो भूतपिशाचतेभ्यस्तथैवासुरदूषतः सर्वतः पितरो रक्षां कुर्वन्तु मम नित्यशः विश्वो विश्वभुगाराध्यो धर्मो धन्या शुभाननः भूदितो भूतकृद्भूतिः पितॄणां ये गणा नव कल्याणः कल्यदः कर्ता कल्यः कल्यतराश्रयः कल्यता हेतुरन्ध षडिमेते गणा स्मृता वरो वरेण्यो वरदस्तुष्टिदः पुष्टिदस्तथा विश्वपाता तथा धाता सप्तैते च गणा स्मृता महान् महात्मा महितो महिमावान् महाबल गणा पञ्च तथैवेते पितॄणां पापनाशना सुखदो धन्यदाश्चान्यो धर्मदो धन्यस्य भूतिदः पितॄणां कथ्यते चैव तथा गणचतुष्टयम् एकत्रिंशत् पितृगणा येर्व्याप्तमखिलं जगत् तैवात्र पितृगणास्तुष्यन्तु च मदाहितात् मार्कण्डे उवाच एवं तु स्तुवतस्तस्य तेजसोराशिरुत्थितः प्रादुर्बभूव सहसा गगनव्याप्तिकारकः तद्दृष्ट्वा सुमहस्तेजः समाच्छाद्य स्थितं जगत् जानुभ्यामवनीं गत्वा रुचिः स्तोत्रमिदं जगौ रुचिर्वाच अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तोर्षाणां तथान्येषां
तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसुस्तथा तन्नमस्याम्यहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च वायव्यग्रो नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यः सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यश्च तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणि योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवन्यान् नमस्यामि पितॄन्नहम् अग्निसोममयं विश्वं यद एतदशेषतः ये च तेजस ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु सदा भुजः। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्युशिक्षितं गजेन्द्र उवाच नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माश्च परस्तं प्रपद्ये स्वयं भुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद् विभातं क्वचिदतिरोहितं अविद्धदृक्षाक्षुभयं तदेक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृष्णो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारेऽभिविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरुतं यथा नटस्याकृतभिर्विचेष्टितो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्तलोकव्रतमव्रणम्बरे भूतात्मभूतासुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवायः स्वमाययातानुनकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोररूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्थिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृते नमः सर्वेन्द्रियगुणदृष्टे सर्वप्रत्ययहेतवे अशताच्छाय युक्ताय सदाभासाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय
गुणारचिन्नाच्चिदूष्मपाय तत्सोभिविस्फूर्जितमानसाय निष्कर्म भावेन विवर्जितागमस् स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांसेन सर्वतनुभृन्मनसे प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तिर्दुष्प्राप्रणाय गुणसङ्गविवर्जिताय मुक्ताभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तकामा भजन्त इष्टां गतिमाप्नुवन्ति किं त्वाशिशूरात्यविदेहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्धं वाचन्ति ये वै भगवत्प्रपन्न अद्यद्भुतं तच्चरितं सुमङ्गलं गायन्ते आनन्दसमुद्रमग्ना तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरं मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकश्चराचरा नामरूपविभेदेन फलव्या च कलया कृता यथार्चिषुग्ने सवितुर्गभस्तयो निर्यान्ति संयान्तसकृत्सरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनः खानि शरीरसर्गा सवेन देवासुरमत्यतिङ्गा न स्त्री न षण्ढो न पुमान जन्तुः नायं गुणः कर्म न च सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमिहामुया किम् अन्तर्बहिश्चावृतये भयून्या इच्छामि कालेन न यस्य विपल्लवस्तस्यात्मलोकावरुणस्य मोक्षम् सोऽहं विश्वसृजं विश्वं विश्ववेदसां विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनो यं न प्रपश्यन्ति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिरधिगुणाय प्रपन्नपालाय दुरन्तशक्तये करीन्द्रियाणामयवाप्यवर्तमने नायं वेद समात्मानं यच्छक्त्याहं धिया हतं तं दुरत्ययमाहात्म्यं भवन्तमितोऽस्म्यहम् श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गविधाभिमाना नैते यतोपससपुर्निखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तत्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजयेशः संस्तुवभिः छन्दोमयेन गरुडेन समुह्यमानश्चक्रायुधो मध्यगमदासु यतो गजेन्द्र सोऽन्तः सरस्सुरबलेन गृहीतार्तो दृष्ट्वा गरुत्तमतिहरिं जघ उत्पातचक्रम् उच्छित्तसाम्बुजकरं गिरमाह कृच्छ्रान् नारायणोऽखिल गुरु भगवन्नमस्ते तं वीक्ष पीडदमजः सहसावतीर्य सग्राहमासु सरसा कृपयोज्जहार ग्राहाद्विपाटितमुखाद्धरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् श्रीपितृगायत्री स्तोत्रम् ॐ पितृगणाय विद्महे जगद्धारिणे धीमहि तन्नो पितृप्रचोदयात् ॐ देवताभ्यः पितृभ्यश्च महायोगिभ्य एव च नमः स्वाहायै स्वधायै
नित्यमेव नमो नमः।